व्ययं प्रागारि जन्मगोत्पन्ना सानगाद्या महर्षयः पंचवेदा प्रवक्तारः त्वत्तव्यासे निरन्तरो सद्योजादादिवक्त्रेभ्यः पञ्चभ्यो ये विजिङ्गरे मन्वादिभ्यो नमः पञ्चा ब्रह्मभ्यस्तेभ्यान्वः पञ्चब्रह्मस्वरूपायाः सृष्टिस्थित्यादिकारकाः ब्रह्म विष्णुमहेशेन्द्र सूर्यमूर्तेस्मराम्यः पञ्चाशत्कोटिविस्तीर्णा भूमण्डलनिवासिनः तेभ्यो ब्रह्मकुलीनेभ्यो ब्राह्मणेभ्यो नमो नमः सकलभुवनवीदं भाति यस्य स्वरूपं निगममृतमाद्यं कारणं ब्रह्ममूर्तेः प्रणवमयमजन्यो प्राणिनां हृन्निवासं प्रकृतिनिमिरपालो सुदरत्वं भजामि यतो यशदेव निशन्तरे भुक्तेरग्नेशवत्नदे आपो वायुदकं सर्व विश्वाभूतान्यावः प्राणाव आवः वशव आपो नमापो मृतमापः सम्राडापो विराडापस्वराडापः छन्दा गुस्यापो ज्योते गुस्यापो यदो गुस्यापः सत्यमापः सर्वादे वद आपो भवशवरापवोन् తర్వాత తమలపాకు నీటిలో ముంచి నీటిని ముమ్మారుగా తిప్పుతూ ఉండండి. ओम गंगे यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले संसन्निधिं आयान्तु श्रीमन्महागणाधिपति पूजार्थं गिरवारस्य भवानुकोण्डि दुरितक्षयकारकाः कलशूरिकेन पूजा द्रव्याणि संप्रोक्ष మీరు తెచ్చినటువంటి పూజా సామాగ్రి మీద నీటిని చల్లండి. आयान्तु श्रीमन्महागणाधिपति पूजार्थं गिरवारस्य दुरितक्षयकारकाः कलशूरिकेन पूजा द्रव्याणि संप्रोक्ष देवो गणपति मीद चल्ली मी मीद चल्लुकोवाली आत्मानज संप्रोक्ष यजमानस्य यजमान्येन शिरः संप्रोक्ष अपवित्रः अपवित्रो वा सर्वावस्थान्गतो विवा यस्परेत् पुण्डरीकाक्षो सबाह्याभ्यन्तरस्सुते पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षायते नमो नमः తర్వాత చేతులు కక్షలు పుష్పాలు తీసుకొని మీ మనసులో ఎటువంటి కోరికలు ఉన్నాయో అవన్నీ కూడా నెరవేరాలని చెప్పేసి మనస్ఫూర్తిగా మనసులో గణపతికి విన్నపించుకుంటూ ఉండాలి. ओम गंगणपतये नमो नमः गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्मन्नोतिभिस्सीदसादनो एकदन्तो चतुर्हस्तो पाशमङ्कुशधारिणो रदन्तवर्णो हस्ते बिभ्राणमूषगद्वजो रक्तो लम्भोदरो सूर्यभगन्नको रक्तवासदो रक्तगन्धानुलुप्ताङ्गो रक्तपुष्पैः सुपूजितो भक्तानुकम्पितं देवो जगत्कारणमच्युतो आविर्भूतन्ददस्याधो प्रकृतेः पुरुषात् परो एवं ध्यायितयो नित्यं स योगे योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तलम्भोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् महागणाधिपतये नमो नमः अक्षतले